सरस्वती सूक्तम् ऋग्वेद संहिता। ॐ इयमददाद्रभसंऋणच्युतं दिवोदासं वध्र्यश्वाय दाशुषेया शश्वन्तमाचखादावसं ताते दात्राणि तविषा सरस्वती। इयं शुष्मेभिर्विसखा इवारुजत्सानु गिरीणां तविषेभिरोर्मिभिः पारावतघ्निमवसे सुवृक्तिभिः सरस्वतीमा विवासे मधीतिभिः सरस्वती देवनिधो निबर्ह्य प्रजां विश्वस्य वृषयस्य मायिनः उत क्षितिभ्यो वनीरविन्दो विषमेभ्यो अस्रवो वाजिनीवती। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रवतु। यस्त्वा देवी सरस्वत्युपब्रूते धने एहिते इन्द्रन्न वृत्रतुर्ये त्वं देवी सरस्वत्यवाजेषु वाजिनी रदा पूषेव नः सनिम् उत स्या नः सरस्वती घोरा हिरण्यवर्तनिः वृत्रघ्निवष्टि सुष्टुतिं यस्या अनन्तो अह्नुतस्त्वेषश्चरिष्णोरर्णवः अमश्चरतिरोरुवत। सा नो विश्वा अतिद्विषस्वसृरन्या ऋतावरी अतन्नहे एव सूर्यः उत नः प्रिया प्रियासु सप्तस्वसा सुजुष्टा सरस्वती स्तोम्या आभूत आपपृषे पार्थिवान्युरुरजो अन्तरिक्षं सरस्वती निदस्पातु त्रिषधस्था सप्तधा आतुः पञ्च जाता वर्धयन्ति वाजे वाजे हव्या भूत प्रयामहिम्ना महिना आसुचेकिते द्युम्नेभिरन्या अपसामपस्तमा रथ इव बृहति विभ्वने कृतोपस्तुत्या चिकितुषा सरस्वती सरस्वत्यभिनो नेशिवस्यो मापस्फरीः स्वरिः पयसा मान आधक जुषस्व नः सख्या विश्या च मा त्वत्क्षेत्राण्यरणानि गन्म प्रक्षोदसाध्यायसा सस्रएषा सरस्वती धरुणमायसी पूः प्रभावधाना रथे एव याति विश्वा अपो महिना सिन्धुरन्याः एका चेतत् सरस्वती नदीनां शुचीर्यति गिरिभ्य आसमुद्रात् रायश्चेतन्ति भुवनस्य भूरे घृतं पयो दुदुहे नाहुषाय। स वा आवृधे नर्यो योषणासु वृषा शिशुर्वृषभो यज्ञियासु। स वाजिनं मघवद्भ्यो दधाति विसातये तन्वं मामृजीत। उतस्या नः सरस्वती जुषाणोप श्रवत् सुभगा यज्ञे अस्मिन्। मितज्ञोभिर्नमस्यैरिया नारायायुजा चिदुत्तरा सखीभ्यः। इमा जुह्वा आनायुग्मदा नमोभिः प्रतिस्तोमं सरस्वती जुषस्व। तव शर्मन् प्रियतमे दधाना उपस्थेयाम शरणं न वृक्षम्। अयमु ते सरस्वती वसिष्ठो द्वारा वृतस्य सुभगे व्यावह। वर्धशुभ्रे स्तुवते रासि वाजान् यूयं पात स्वस्तिभिः सदा नः। बृहदु गायिषे वचो सूर्या नदीनां सरस्वतीमिन्महया सुवृक्तिभिस्तोमैरवासि वसिष्ठ रोदसी। उभे यत्ते महिना शुभ्रे अन्धसि अधिक्षियन्ति पूरवः। सा नो बोध्यवित्री मरुत्सखा चोदराधो मघोनां भद्रमिद्भद्रा कृणवत् सरस्वत्यक त्यकवारी चेतति वाजिनीवती। गृणाना जमदग्निवत्स्तुवाना च वसिष्ठवत्। जनीयन्तोऽन्वग्रवः पुत्रीयन्तः सुदानवः सरस्वन्तं हवामहे। ये ते सरस्व ऊर्मयो मधुमन्तो घृतश्च्युतः तेभिर्नो विता भव। पीपिवांसं सरस्वतस्तनं यो विश्वदर्शतः भक्षीमहि प्रजामिषम्। अम्बितमे नदीतमे देवितमे सरस्वती। अप्रशस्ता इव स्मसि प्रशस्तिमम्बनस्कृधि। त्वे विश्वा सरस्वती श्वितायुंषि देव्यां शुनहोत्रेषु मत्स्व प्रजां देवी दिदिड्ढिनः। इमा ब्रह्म सरस्वती जुषस्व वाजिनीवती। या ते मन्म कृत्समदा ऋतावरी प्रिया देवेषु जुह्वति। पावकानः सरस्वती वाजेभिर्वाजिनीवती। यज्ञं वष्टु धिया वसुः। चोदयित्री सुनृतानां चेतन्ति सुमतीनां यज्ञं दधे सरस्वती। महो अर्णः सरस्वती प्रचेतयति केतुना। धियो विश्वा विराजति। सरस्वतीं देवयन्तो हवन्ते सरस्वतीमध्वरे तायमाने। सरस्वतीं सुकृतो अह्वयन्त सरस्वती दाशुषे वार्यन्दात। सरस्वती या सरथं ययाथ स्वधाभिर्देवी पितृभिर्मदन्ति। आसद्यास्मिन् बर्हिषि मादयस्वानमीवा ईश आधेयस्मे। सरस्वतीं यां पितरो हवन्ते दक्षिणायज्ञमभिनक्षमाणाः। सहस्रार्धमिळो अत्र भागं रायस्पोषं यजमानेषु धेहि। आनो दिवो बृहतः पर्वतादा सरस्वती यजता गन्तु यज्ञं हवं देवी जुजुषाणा घृताची शग्मान्नो दिवाच मुशती शृणोतु। राकामहं सुहवां सुष्टुति हुवे शृणोतु नः सुभगा बोधतुत्मना। सीव्यत्वपःसूच्याच्छिद्यमानया ददातु वीरं शतदायमुक्थ्यं। यास्ते राके सुमतयः सुपेशसो याभिर्ददासि दाशुषे वसूनि। ताभिर्नो अद्य सुमना उपागहि सहस्रपोषं सुभगेरराणा। सिनीवाली पृथुष्टके या देवानामसि स्वसा। जुषस्व हव्यमाहुतं प्रजां देवी दिदिड्ढीनः। या सुबाहुस्वङ्गुरिः सुषुमा बहुसुवरी। तस्यैः विष्पत्न्यै हविस्सिनीवाल्यै जुहोतन। या गुङ्गुर्या सिनीवाली या राका या सरस्वती। इन्द्राणीमौह ऊतये वरुणानीं स्वस्तये। ॐ शान्ति शान्ति शान्तिः।